నా పేరు పిడబర్తి కృష్ణ ప్రభాకర కార్తికేయ శర్మ. ఇప్పుడు నేను సంకటనాశ గణేశ స్తోత్రం, గణేశ భుజంగం, గణేశ పంచరత్నం, గణేశ షోడశనామాలు చెప్పబోతున్నాను. సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమ్రకేతుర్గణాధ్యక్షో బాలచంద్రో గజాననః వక్రతుండశూర్పకర్ణో హేరంబస్కందపూర్వజः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते. अथ संकटनाशन गणेश स्तोत्रम्. नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यमायुः कामार्थसिद्धये. प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं. द्वादशैतानि नामानि त्रिसन्ध्यां यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते. विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं. जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्. संवत्सरेण सिद्धं च लभते नात्र संशयः. अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः. अथ गणेशभुजङ्गं. वृत्तं भुजङ्गप्रयातं, लक्षणं भुजङ्गप्रयातं भवेद्यश्चतुर्भिः. रणत्क्षुद्रघण्टानिनादाभिरामं चलत्ताण्डवोद्दण्डवत्पद्मतालं लसत्तुन्दिलाङ्गोपरिव्यालहारं गणाधीशमीशानसूनुन्तमीडे. ध्वनिध्वंसवीणालयोल्लासिवक्त्रं स्फुरच्छुण्डदण्डोल्लसद्बीजपूरं गलद्दर्पसौगन्ध्यलोलालिमालं गणाधीशमीशानसूनुन्तमीडे. प्रकाशज्जपारक्तरत्नप्रसूनप्रवालप्रभातारुणज्योतिरेकं प्रलम्बोदरं वक्रतुण्डैकदन्तं गणाधीशमीशानसूनुन्तमीडे. विचित्रस्फुरद्रत्नमाला किरीटं किरीटोल्लसच्चन्द्ररेखा विभूषं विभूषैकभूषं भवध्वंसहेतुं गणाधीशमीशानसूनुन्तमीडे. उदञ्चद्भुजावल्लरी दृश्यमूलोच्चलद्रोदता विभ्रमभ्राजलक्षं मरुत्सुन्दरी चामरैः सेव्यमानं गणाधीशमीशानसूनुन्तमीडे. स्फुरन्निष्ठुरालोलपिङ्गाक्षितारं कृपाकोमलोदारलीलावतारं कलाबिन्दुगङ्गीयते योगिवर्यैर्गणाधीशमीशानसूनुन्तमीडे. यमेकाक्षरं निर्मलं निर्विकल्पं गुणातीतमानन्दमाकारशून्यं परं पारमोङ्कारमाम्नायगर्भं वदन्ति प्रगल्भं पुराणन्तमीडे. चिदानन्दसान्द्राय शान्ताय तुभ्यं नमो विश्वकर्त्रे च हर्त्रे च तुभ्यं नमोऽनन्तलीलाय कैवल्यभासे नमो विश्वबीजप्रसीदेश सूनो. इमं सुस्तवं प्रातरुत्थाय भक्त्या पठेद्यस्तु मर्त्यो लभेत् सर्वकामान्. गणेशप्रसादेन सिद्ध्यन्ति वाचो गणेशे विभो दुर्लभं किं प्रसन्ने. अथ गणेशपञ्चरत्नं. वृत्तं पञ्चचामरं, लक्षणं जरौ जरौ जगाविदं वदन्ति पञ्चचामरं. मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं. न ते तरातिभीकरं नवोदिताकभास्वरं नवत्सुरारिनिर्जरं नताधिकापदुर्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गजेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतान् नमस्करोमि भास्वरम्. अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं
प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहिताय रष्टभूतिमभ्युपैति सोचिरात् వయసుకు మించిన ప్రావీణ్యంతో కార్తికేయ చాలా అద్భుతంగా చెప్పాడు కదండి. ఇంకొకసారి కంటాల